ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। नूतनजल धर रुचजे गोपवधूटी दुकूलचोराज तस्मै कृष्णाय नमः। संसारमहीर्हस्य बीजाय चूडामणिकृतविधुर्वलयीकृतवासुकिः लीलाताण्डवपण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलम्बुधौ विधुमुख श्रीगौरवास्यां पुजात ज्ञात्वाशेषमतं मितेन वचसा सिद्धान्तमुक्तावली गूढार्थान् स्तनुते यथामिति महादेवः परेषां मुदे। इदानीं द्वन्द्वस्य कथं नाम द्वन्द्वस्थले कथं शक्तिलक्षणा योः कथं वा तत्र लक्षणयोः कथं वा व्यवस्था इति। द्वन्द्वे तु तत्र इतरेतरद्वन्द्वे तु इति दिनकर्याम् उक्तम्। मूले द्वन्द्वे तु इत्यस्य किमर्थं तथा इत्युक्तौ तत्र पङ्क्तिं पश्यामश्चेत् द्वन्द्वे तु न लक्षणा इति अस्ति अन्ततो गत्वा। नाम द्वन्द्वे तु धवकजरौ छिन्दी इत्यादौ धवः खिदरश्च विभक्त्यर्थ द्युत्तप्रकारेण बुध्येते तत्र न लक्षणा अन्ततो गत्वा द्वन्द्वे तु न लक्षणा इति भवति। परं वस्तुगत्या अग्रे गत्वा समाहारद्वन्द्वे तु उत्तरपदस्यैव पदार्थद्वय विशिष्ट साहित्ये नाम समुदाये लक्षणा इत्यादिकम् उच्यते। उत्तरपदस्य किं समुदाये लक्षणा पूर्वोत्तरपदार्थ विशिष्ट समुदाये लक्षणा यथा अहिनकुलम् इति स्वीक्रियते चेत् अहिनकुल समुदाये नकुल पदार्थ पदस्य लक्षणा इत्यादिकम् अग्रे गत्वा उच्यते। तर्हि यदि द्वन्द्वे तु न लक्षणा इति साधारणतया द्वन्द्वत्वावच्छेदेन लक्षणाभावः इत्यर्थः मूलात् लभ्यते। तत् न संगच्छते इत्यतः अत्र व्याख्यायाम् अस्यां पङ्क्तौ द्वन्द्वे तु इत्यस्य इतरेतरद्वन्द्वे तु इति तत्र दत्तम्। इदानीं तत्र मीमांसकमतस्य अनुवादः आदौ भवति। तत्र मीमांसकानां मते तु साहित्ये लक्षणा इति स्वीकर्तव्यम् इति साहित्यमपि तत्र बोध्यते इति स्वीकर्तव्यम् इति। किमर्थं स्वीकर्तव्यम् इति चेत् तत्र धवखदिरौ इत्यत्र धवत्वं खदिरत्वं च प्रत्येकं न उद्देश्य तावच्छेदकम्। नाम धवखदिरौ इति यद्युच्यते तदा विभक्त्यर्थ संख्या निरूपितोद्देश्य तावच्छेदकम् किं भवेत् नाम किं धवद्वयमपि यत्र भवति अभिप्रेतं तत्रापि धवखदिरौ इति भवति वा उत उभयत्रापि द्वित्वम् अभिप्रेतं वा धवखदिरयोः द्वित्वम् अभिप्रेतं न साधारणतया धवखदिरयोः उभयत्र मिलित्वा द्वित्वं नाम केवल धवद्वयसत्वे केवल खदिरद्वयसत्वे वा धवखदिरौ इति तु प्रयोगः न भवति। तत्र नियमः अपि एवं रीत्या अस्ति। तत्र उद्देश्यतावच्छेदकं किम् इति तत्र स्वीकृतव्यं नाम तत्र निश्चेतव्यं किमुद्दिश्य किं विधीयते प्रकृत्यर्थमुद्दिश्य तत्र द्वित्वं विधीयते इति वक्तव्यं। द्वित्वं तत्र प्रकारतया अन्वेति इत्यतः तर्हि तत्र धवत्वं खदिरत्वं प्रत्येकम् उद्देश्यतावच्छेदकं वा इत्युक्तौ तथा न। किमर्थम् इति चेत् सुपाम् उद्देश्यतावच्छेदक व्याप्य संख्याबोधकत्वस्य किं द्युत्तत्वेन सुपां नाम विभक्तीनां सुब्विभक्तीनां उद्देश्यतावच्छेदक व्याप्य संख्याबोधकत्वं नाम विभक्तीनां संख्याबोधकत्वमपि अस्ति। यथा द्वित्वादिविभक्तीनां कर्मत्वाद्यर्थबोधकत्वं तद्वदेव एकवचनस्य एकत्वसंख्याबोधकत्वं द्विवचनस्य द्विवचनविशिष्टस्य तस्य द्वित्वसंख्याबोधकत्वं बहुवचने तत्र तु तृत्वसंख्याबोधकत्वम् इत्यादिकं तु वक्तव्यं। सु औजस् इत्यादि अहम् औक्षस् इति वा स्वीकुर्मः। तर्हि एतेषाम् उद्देश्यतावच्छेदक व्याप्य संख्याबोधकत्वम् इति तत्र वक्तव्यं। किमर्थम् एवं रीत्या स्वीकर्तव्यम् इति चेत् घटाकाशौ इति प्रामाणिकप्रयोगः अस्ति।
घटाकाशौ इति प्रामाणिकप्रयोगः अस्ति। आकाशौ इति तु प्रामाणिकप्रयोगः नेष्यते। यतः आकाशौ इत्यत्र घटौ इतिवत् घटस्य यथा व्यक्तिद्वयं सम्भवति तद्वद् आकाशस्य व्यक्तिद्वय असम्भवात् आकाशौ इति प्रयोगः नेष्यते। किन्तु घटाकाशौ इति तु प्रयोगः इष्यते। तथा च तत्र उद्देश्यतावच्छेदकव्याप्यसङ्ख्यायाः अत्र कश्चन सम्बन्धविशेषः अङ्गीक्रियते। साधारणतया द्वित्वादिसङ्ख्यानां सम्बन्धद्वयमुच्यते, पर्याप्तिसम्बन्धः, समवायसम्बन्धः इति। तत्र केवलपर्याप्तिसम्बन्धः, स्वरूपसम्बन्धात्मकपर्याप्तिसम्बन्धः इति अन्यत् किञ्चित् स्वीकर्तव्यम् इति अत्र किञ्चित् सूक्ष्मं तत्र ज्ञातव्यमस्ति। यथा स्वात्मकपर्याप्त्याख्यस्वरूपसम्बन्धेन इति वक्तव्यम्। स्वात्मकपर्याप्त्याख्यस्वरूपसम्बन्धेन उद्देश्यतावच्छेदकव्याप्यसङ्ख्यायाः तत्र अन्वयः वक्तव्यम् इति। किम्बो श्रूयते वा? एवं श्रूयते आचार्य। तर्हि तत्र नाम किमर्थम् एवं स्वीकर्तव्यं नाम उद्देश्यतावच्छेदकं यदस्ति तद् व्याप्यसङ्ख्या द्वित्वादि या सङ्ख्या अस्ति तस्याः तदात्मक नाम द्वित्वात्मक पर्याप्त्याख्यस्वरूपसम्बन्धः इति विशेषः कश्चन सम्बन्धः अत्र ग्राह्यः। किमर्थम् इति चेत् केवलपर्याप्तिसम्बन्धः, समवायसम्बन्धः इति सम्बन्धद्वयं प्रसिद्धं द्वित्वादिसङ्ख्यानां। यदि केवलपर्याप्तिः एव सम्बन्धः, यदि तादृशसङ्ख्यायाः सम्बन्धः इति स्वीक्रियते तर्हि आकाशौ इति प्रयोगस्य प्रामाण्यं स्यादेव। किमर्थम् इति चेत् घटाकाशौ इत्यत्र घटाकाशौ इति प्रामाणिकः प्रयोगः अस्ति। तत्र औ इति विभक्तेः द्वित्वमप्यर्थः। तच्च द्वित्वं केवलपर्याप्तिसम्बन्धेन समवायसम्बन्धेन च आकाशे अपि विद्यते इति कृत्वा केवलपर्याप्तिरेव अथवा समवायः एव सम्बन्धः इति यदि स्वीक्रियते किं विभक्त्यर्थद्वित्वादिसङ्ख्यायाः, तदा किं भवति? आकाशे केवलपर्याप्तिसम्बन्धेन द्वित्वाख्यसङ्ख्यायाः सत्त्वात् अथवा समवायसम्बन्धेन वा सत्त्वात् यथा घटाकाशौ इति प्रयोगः प्रामाणिकः स्यात् तद्वद् आकाशौ इति प्रयोगः अपि प्रामाणिकः स्यात्। अतः तद्वारणार्थं द्वित्वादिसङ्ख्यानाम् अत्र कश्चन सम्बन्धविशेषः ग्राह्यः। स च स्वात्मकपर्याप्त्याख्यस्वरूपसम्बन्धः इति उच्यते। स्वात्मक नाम किम्? उद्देश्यतावच्छेदकव्याप्यीभूत संख्यात्मिका सा पर्याप्तिः, सादृशपर्याप्त्याख्यः सः स्वरूपसम्बन्धः। नाम अयं कश्चन विलक्षणः स्वरूपसम्बन्धविशेषः। यत्र क्वापि अस्माभिः यदा निर्वचनं वक्तुं न शक्यते तत्र स्वरूपसम्बन्धः इति उच्यते। अथवा तदेव रूपं नाम द्वित्वमेव तत्र स्वरूपं, द्वित्वस्वरूपमेव भवति सः सम्बन्धः, तस्यापि पर्याप्तिरित्यर्थः, पर्याप्तिः इति संज्ञा। तर्हि तादृशसम्बन्धेन तद्वर्तते इति वक्तव्यम्। अनेन सम्बन्धेन तु द्वित्वं यदस्ति तत् आकाशे न भवति इत्यतः आकाशौ इति प्रयोगः न भवति। अन्त्यतो गत्वा उद्देश्यतावच्छेदकव्याप्यत्वं द्वित्वादौ व्याप्यीभूता या संख्या द्वित्वादिः स एव किम् अवादि नाम द्विवचन बहुवचन विभक्तीनाम् अर्थः इति वक्तव्यम्। इदानीं यद्युद्देश्यतावच्छेदकं धवत्वं खदिरत्वं इति स्यात् वा स्यात् तर्हि किं भवति? आकाशत्वमपि कदाचित् उद्देश्यतावच्छेदकं भवितुमर्हति। किं स्वीकृत्य? घटाकाशौ इति प्रयोगमादाय। तर्हि घटाकाशमित्यत्र आकाशत्वमपि यद्युद्देश्यतावच्छेदकं तर्हि तद्व्याप्या या संख्या या अस्ति द्वित्वसंख्या इत्यादिकं तदा क्लेशः भवति। तद्वारणार्थं यदि पूर्वोक्तरीत्या स्वात्मकपर्याप्त्याख्यस्वरूपसम्बन्धः स्वीक्रियते, आकाशत्वव्याप्यद्वित्वस्य तु तेन सम्बन्धेन आकाशे तु सम्बन्धः न सम्भवति इत्यतः तत्र यद्यपि वार्यते तथापि धवद्वयसत्वेपि खदिरद्वयसत्वे अपि धवखदिरौ इति प्रयोगापत्तिर्वर्तते एव। अत्र किमुच्यते पश्यतु।
धवखदिरौ इत्यत्र धवत्वं खदिरत्वं च प्रत्येकं न उद्देश्य तावच्छेदकम् सुपाम् उद्देश्य तावच्छेदक व्याप्य संख्याबोधकत्वस्य आकाशौ इत्यादि वाक्ये प्रामाण्यापत्तिभिया क्लृप्तत्वेन इदं स्वीकर्तव्यम् धवद्वयस्य खदिरद्वयस्य वा बोधापत्तेः तर्हि उद्देश्यतावच्छेदक व्याप्य संख्या नाम धवद्वयगत संख्या अथवा खदिरद्वयगत संख्या तर्हि तदानीमपि तादृश बोधापत्तिः परं तत्र किं वक्तव्यं खदिरपदस्य धवखदिर साहित्याश्रये लक्षणा उपगम्यते इदं मीमांसकमतं तर्हि इतरेतरद्वन्द्वे अपि समाहारद्वन्द्वे इव उत्तरपदस्य लक्षणा समाहारद्वन्द्वे तु समुदाये लक्षणा अत्र तु साहित्ये लक्षणा इति एतेषाम् अभिप्रायः साहित्यविशिष्टे साहित्याश्रये लक्षणा तर्हि धवखदिरौ इत्यत्र खदिरपदस्य धवखदिर साहित्यविशिष्टे लक्षणा धवपदं तात्पर्यग्राहकम् इति स्वीकर्तव्यम् एवञ्च उद्देश्यतावच्छेदिकी भूत तादृश साहित्यव्याप्यत्वं न वृत्तिद्वित्वस्य तर्हि इदानीम् उद्देश्यतावच्छेदकं किं भवति धवद्वय साहित्यं धवखदिर साहित्यं धवखदिर साहित्य व्यापीभूतं यद्वित्वं तच्चद्वित्वं धवद्वये न संभवति अथवा खदिरद्वये एव वा न संभवति इत्यतः खदिरद्वयवृत्तिद्वित्वबोधापत्तिः धवखदिरौ इत्यादि आपत्तिस्तु इदानीं वार्यते न वा खदिरद्वयवृत्तिद्वित्वस्य अपि तु धवखदिर उभयवृत्तिद्वित्वस्य इति न धवद्वयबोधः धवद्वयादेर्बोधः इति मीमांसकमतम् तत् शङ्कते न च साहित्ये इति तर्हि साहित्ये तु लक्षणा इति लक्षणा स्वीकर्तव्या इति मीमांसकानां मतं न च साहित्ये लक्षणा इति वाच्यम् इति इत्यस्य वाक्यस्य अयं भवति पूर्वरङ्गम् इदं भवति पूर्वरङ्गम् अत्र इदानीं विकल्प्यदूषणं साहित्यं नाम किं सहवृत्तित्वं वा एकक्रियान्वयित्वं वा सहवृत्तित्वं साहित्यं लक्ष्यम् उत एकक्रियान्वयित्वम् इति विकल्प्य आद्यं दूषयति सहवृत्तित्वं नाम किम् एकदेशवृत्तित्वं सामानाधिकरण्यम् इत्यभिप्रायः एकदेशवृत्तित्वं सहवृत्तित्वम् इदानीं साहित्यं नाम किं धवखदिर साहित्यं नाम धवखदिरयोः एकदेशवृत्तित्वम् इति यदि स्वीक्रियते तर्हि तस्य दूषणं भवति साहित्यशून्ययोरपि द्वन्द्वदर्शनात् साहित्य शून्ययोरपि द्वन्द्वं दृश्यते समासः दृश्यते नाम धवः एकत्र अस्ति खदिरः अपरत्र अस्ति अतः रामः एकत्र अस्ति कृष्णः अपरत्र अस्ति तथापि रामकृष्णौ इति प्रयोगः तु दृश्यते रामकृष्णौ भ्रातरौ यद्यपि रामः काश्यामस्ति कृष्णः मथुरायामस्ति तथापि रामकृष्णौ इति प्रयोगस्तु रामकृष्णौ भ्रातरौ इति प्रयोगस्तु सम्भवति अतः तत्र एकदेशवृत्तित्वं नाम सह अवस्थानत्वरूपं साहित्यं तत्र न सम्भवति इति दर्शितं साहित्यशून्ययोरपि द्वन्द्वदर्शनात् इदानीं द्वितीयं भवति किम् एकक्रियान्वयित्वं न च एकक्रियान्वयित्वरूपं साहित्यमस्ति इति वाच्यं तत्र तु एकक्रियान्वयित्वमस्ति रामकृष्णौ किं पश्य धवखदिरौ पश्य इत्यस्ति तत्र एकक्रियान्वयित्वम् अस्ति खलु दृशिर्धात्व नाम दर्शनरूप धात्वर्थ अन्वयित्वं तु उभयत्रापि कर्मत्वरूपं तत्र उभयत्रापि अन्वयति इत्यतः क्लेशः नास्ति इति चेत् क्रियाभेदेपि धवखदिरौ पश्य छिन्दी इत्यादि दर्शनात् धवं पश्य खदिरं छिन्दी इत्यस्मिन् अर्थे तात्पर्ये धवखदिरौ पश्य छिन्दी इति प्रयोगः अस्ति धवपदार्थे तावत् दर्शनकर्मत्वस्य खदिरपदार्थे तु छेदनकर्मत्वस्य तत्र अन्वयः अभिप्रेतः तथापि तत्र प्रयोगः प्रामाणिकः दृश्यते अतः एकक्रियान्वयित्वरूपं साहित्यम् इत्यपि तत्र वक्तुं नैव शक्यते तत्र अग्रे गत्वा अत्र किम् उच्यते दिनकर्यां वस्तुगत्या एकक्रियान्वयित्वस्य धवखदिरयोः सत्त्वेपि एकक्रियान्वयित्वस्य शाब्दबोधाभावात् इदमुच्यते धवखदिरौ पश्य इत्यत्र एकक्रियान्वयित्वमस्ति इति यद्यपि आपाततः स्वीक्रियते तथापि इदं यत् साहित्यम् एकक्रियान्वयित्वरूपं तत् लाक्षणिकः अर्थः किमुक्तं धवखदिरौ इत्यत्र खदिरपदस्य धवखदिर साहित्याश्रये लक्षणा इत्युक्तं
किं साहित्यम् एकक्रियान्वयित्वरूपं साहित्यं शाब्दबोधे विषयो भवति वा इत्युक्तौ न भवति। तर्हि कथं वा इदं लक्षणा तत्र लक्षणा इति स्वीकर्तुं शक्यते? तावदेव न, इदमुपलक्षणमित्यनेन चैत्रमैत्रौ गच्छतः इत्यादौ अन्यदपि क्लेशः अस्ति। किमिति? चैत्रादिपदस्य यदि साहित्यविशिष्टे लक्षणा, नाम चैत्रमैत्रौ इत्यत्र मैत्रपदस्य चैत्रमैत्र किं साहित्याश्रये यदि लक्षणा स्वीक्रियते तदा साहित्यस्य व्यासज्यवृत्ततया, साहित्यं नाम किम्? एकक्रियान्वयित्वम्, इदं व्यासज्यवृत्ति इत्युक्तं। नाम उभयत्र विद्यते इति वक्तव्यं खलु, एकदा एव उभयत्र विद्यते इति वक्तव्यं। तदवच्छेदेन, नाम साहित्यावच्छेदेन अव्यासवृत्तेः गमनकर्तृत्वस्य अन्वयासम्भवः इत्यपि बोध्यं। चैत्रमैत्रौ गच्छतः, तर्हि गमनकर्तृत्वं चैत्रमैत्रयोः उच्यते। किन्तु इदानीं चैत्रमैत्रयोः कथम् अस्ति शाब्दबोधे विषयत्वं? साहित्यान्तर्गततया, साहित्यपदार्थस्य विशेषणतया चैत्रमैत्रयोः तत्र भानं भवति इति वक्तव्यं। यतः चैत्रमैत्रसाहित्यविशिष्टे चैत्रमैत्रौ इत्यत्र मैत्रपदस्य लक्षणा इति स्वीकर्तव्यं। गमनकर्तृत्वं यदस्ति तत् किं? कृत्याश्रयत्वं। साहित्यं तु व्यासज्यवृत्ति, कर्तृत्वं तु अव्यासज्यवृत्ति। अव्यासज्यवृत्तेः पदार्थस्य व्यासज्यवृत्तिपदार्थे कथं वा अन्वयः स्यात्? विशिष्टे तथैव वक्तव्यं। व्यासज्यवृत्तिविशिष्टे पदार्थे तस्य अन्वयः अव्यासज्यवृत्ते, नाम उभयत्र एकविधं गमनकर्तृत्वं न सम्भवति। यतः गमनकर्तृत्वं नाम गमनानुकूलकृत्याश्रयत्वं, कृतिश्च आत्मभेदेन भिन्नम्। अतः चैत्रगताकृतिर्भिन्ना, मैत्रगताकृतिर्भिन्ना। अतः तत्र अन्वयः अपि न स्यात् इत्यतः एकक्रियान्वयित्वरूपं साहित्यं यदि स्वीक्रियते तर्हि न केवलं मूले उक्ताः एव दोषाः, नाम धवखजरौ पश्यच्छिन्ति इत्यत्र यत्र एकक्रियान्वयित्वं नास्ति तत्रापि द्वन्द्वसमासः इति यदि तत् न तावत् सः एव दोषः न, अन्येपि दोषाः सन्ति इति सूचितम्। इदानीं तर्हि आशंका भवेत्, इदानीम् अन्ततो गत्वा किमागतम्? एतावत्पर्यन्तं बहुव्रीहिर्दृष्टा, तत्पुरुषः दृष्टः, कर्मधारयः दृष्टः, इदानीं द्वन्द्वः। अनयोः एतेषु कः भेदः स्यात् इत्युक्तौ तत्पुरुषे तावत् पूर्वपदस्य लक्षणा, बहुव्रीहौ उत्तरपदे लक्षणा। इदानीं तु न लक्षणा इति यद्युच्यते तर्हि कर्मधारयेपि लक्षणा नास्ति, अत्रापि लक्षणा नास्ति। तर्हि कथं वा कर्मधारयः भिन्नः द्वन्द्वश्च भिन्नः इति वक्तुं शक्यते इत्याशङ्का। ननु यदि द्वन्द्वे न लक्षणा तदा कर्मधारयात् द्वन्द्वस्य को विशेषः इत्यतः किन्त्विति। किन्तु वास्तवो भेदः यत्र तत्र द्वन्द्वः, वास्तविकः भेदः यत्र तत्र द्वन्द्वः इति अन्ततो गत्वा अभेदे समस्यमानपदार्थयोः अभेदे कर्मधारयः, समस्यमानपदार्थयोर्मध्ये भेदे सति द्वन्द्वः इति तस्य अर्थः। नाम भेदे सति, नाम समस्यमानयोः पदार्थयोः वस्तुतः भेदे वर्तमाने सति द्वन्द्वो भवति इति अर्थः। इदानीं सूत्रं भवति, द्वन्द्वविधायकं सूत्रं भवति चार्थे द्वन्द्वः इति। चकारस्य यः अर्थः तस्मिन् अर्थे द्वन्द्वः भवति, नाम समस्यमानयोः पदार्थयोः मध्ये वास्तविको भेदः यत्र तत्र द्वन्द्वः इति तस्य सूत्रस्य अर्थः। इदानीं यथाश्रुतमर्थं स्वीकृत्य तत्र कश्चन विचारः क्रियते। चार्थे द्वन्द्वः इत्यनुशासनं, तत्र चार्थः चत्वारः, चकारस्य अर्थचतुष्टयं, समुच्चय अन्वाचय इतरेतरयोग समाहारभेदात्। समुच्चयः, अन्वाचयः, इतरेतरयोगः, समाहारः इति। इतरेतरयोगः समाहारः इति इदानीम् अस्माभिः ज्ञायते। समुच्चयः नाम किम्, अन्वाचयः नाम किम् इत्युक्तौ घटं पटञ्च आनय, घटं पटञ्च आनय इति यत्र प्रयुज्यते। समुच्चयः नाम यत्र चकारः ययोः पदार्थयोः समुच्चये, नाम समुच्चयः इत्यस्य अर्थः कः इत्युक्तौ उभयोः अपि पदार्थयोः प्रामुख्यं यत्र भवति तत्र समुच्चयः। नाम घटं पटञ्च आनय इत्युक्तौ घटं वा आनयतु पटं वा आनयतु इति न अर्थः।
उभयोः प्रामुख्यमस्ति उभयमपि आनयतु इत्यर्थः नाम घटं पटम् उभयमपि आनयतु नाम उभयोः अपि तत्र प्राधान्यम् आनयनकर्मत्वम् उभयत्र अपेक्षितं नाम अभिप्रेतम् इत्यर्थः अन्वाचयः नाम कः इत्युक्तौ भिक्षामट गां च आनय इति प्रयुज्यते किन्तु तत्र कथं प्रयुज्यते इत्युक्तौ भिक्षामट गां च आनय इत्यत्र अत्र समीचीनं किञ्चित् उदाहरणं दृष्टं किमित्युक्तौ अन्वाचयः इत्यस्ति खलु अनु अनु आचयः आचीयते अनु आचीयते इत्याचयः अनु नाम प्रधानादनु नाम प्रधानस्य अनन्तरम् आचीयते बोध्यते इत्यन्वाचयः नाम प्रधान विषयस्य बोधानन्तरम् अन्यः अपि कश्चित् तत्र बोध्यते तस्य प्राधान्यं नास्ति इत्यर्थः उद्देश्य सिद्ध्यनुद्देश्य सिद्ध्यर्थोपदेशे अन्वाचयः नाम यथा भिक्षाम् अट गामानय इत्यस्य अभिप्रायः कः इत्युक्तौ भिक्षां प्रति गच्छ यदि गां पश्येः ताञ्च आनय इति अत्र भिक्षायाः एव उद्देश्यत्वं न तु गवानयनस्य उद्देश्यत्वं तर्हि तत्र अप्रधानं भवति यत् चकारेण अन्यः यः पदार्थः उच्यते सः अप्रधानः यत्र नाम यदि पश्यसि गां तर्हि ताञ्चानय किन्तु भिक्षां तु अट तर्हि भिक्षायाः अटनं यदस्ति तदेव मुख्यं गवानयनं तु तथा मुख्यं न इति यत्र तत्र अन्वाचयः इति अत्र समुच्चयार्थबोधकचकारः अन्वाचयबोधकचकारः इति आगतमस्ति उभयत्रापि अत्र सामर्थ्याभावात् तत्र समासनिष्ठ क्रियासापेक्षत्वादेव अत्र समासः न भवति नाम अत्र यद् अनयोः समुदायः यदस्ति तत्र सापेक्षत्वात् समासः न भवति नाम तत्र समुच्चय अन्वाचयोः सामर्थ्याभावात् समासो न भवति नाम सामर्थ्यं तत्र न भवति इति इतरेतर समाहारस्थले तावत् सामर्थ्यम् अस्ति इत्यतः तत्र भवति अन्त्यतो गत्वा तर्हि आगतं किं चार्थे द्वन्द्वः इत्यत्र चकारस्य ये चत्वाराः अर्थाः तेषु द्वयोरेव अर्थयोः तत्र समासः भवितुमर्हति इतरेतरयोगे समाहारे च इति तथा च तत्र चार्थस्य भेदव्यपदेशत्वात् भेदे द्वन्द्वः इत्याशयः चकारस्य तर्हि अन्त्यतो गत्वा कः अर्थः इत्युक्तौ भेदः अतः भेदे सति द्वन्द्वः भेदे सति द्वन्द्वः नाम वास्तविक भेदे सति समस्यमानयोः पदार्थयोः वास्तविक भेदे सति द्वन्द्वः इति आगतम् किन्तु वास्तवो भेदः यत्र तत्र द्वन्द्वः इदानीं तत्र मूले एव आशंका अस्ति न च नीलघटयोरभेदः इत्यादौ कथम् किमुच्यते नीलघटयोः इति द्वन्द्वसमासः तयोः अभेदः इति उच्यते तत्र आदौ प्रश्नस्तु भवति नीलघटयोः इत्यत्र कथं वा द्वन्द्वसमासः भवति नीलपदस्य अर्थः कः नीलरूपविशिष्टः सः कः सः घटः खलु तर्हि समस्यमानयोः नीलरूपविशिष्टघटपदार्थयोः मध्ये भेदः एव नास्ति वास्तविकः तर्हि तत्र कथं वा आदौ द्वन्द्वसमासः भवेत् नीलघटयोः इति द्वन्द्वसमासे समासः कथं वा भवितुमर्हति इत्याशङ्का इति चेत् तत्र कथमिति इत्यादौ इत्यत्र वस्तुतः प्रमाणप्रमेय संशय प्रयोजन आदिशब्देन न केवलं नीलघटयोरभेदः इत्येव परन्तु प्रमाणप्रमेय संशय प्रयोजन सिद्धान्त इत्यादि यत् तत्त्वज्ञानान्निःश्रेयसाधिगमः इति प्रथमं सूत्रमस्ति तदपि अभिप्रेत्य प्रकृते अयं प्रश्नः कथम् इति चेत् उच्यते इत्यादौ इत्यादिपदेन प्रमाणप्रमेय इत्यादि सूत्रपरिग्रहः कथम् इति नाम तत्र विव्रियते यदि समासघटकपदार्थयोः यत्र भेदः तत्रैव द्वन्द्वः तदा नीलघटयोः भेदाभावात् कथं द्वन्द्वः इति एकः प्रश्नः द्वितीयः प्रमाणप्रमेय इत्यादि सूत्रे प्रमेयः नाम किं प्रमेयसूत्रं किमस्ति आत्मशरीरेन्द्रियार्थबुद्धिमनः प्रवृत्तिदोषप्रयत्यभावफलदुःखापवर्गास्तु प्रमेयमिति द्वादशविधं प्रमेयम् इति सूत्रं द्वितीयं सूत्रमस्ति नाम प्रमेय विभागसूत्रमिदम्
उद्देश्यसूत्रम् इति सूत्रोपात्त द्वादशविध प्रमेयान्तर्गत मनोबुद्धीन्द्रियाणाम् इदानीम् आत्मा शरीर इन्द्रिय अर्थ बुद्धिमन तत्र मनः अस्ति इन्द्रियाण्यपि सन्ति तर्हि इन्द्रियादीनां मनः मनोबुद्धीन्द्रियाणां प्रमाणत्वम् अस्ति वा न वा तेषां प्रमाणत्वम् अस्ति तर्हि प्रथमं किमस्ति प्रमाणप्रमेय तर्हि प्रमेयान्तर्गतमेव भवति प्रमाणं तर्हि किं जातं प्रमाणप्रमेयोर्मध्ये भेदः एव नास्ति प्रमाणप्रमेयोर्मध्ये इदानीं भेदः नास्ति तर्हि भेदाभावे तत्र किमुच्यते इतरेतरद्वन्द्वः क्रियते प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्तावयव निर्तर्कनिर्णय जल्पवितण्डा हेत्वाभासच्छलजातनिग्रहस्थानानाम् तर्हि अत्र बहुवचनं तर्हि कथं भवति इत्युक्तौ इतरेतरद्वन्द्वसमासे सति इति वक्तव्यं तर्हि समस्यमानयोः पदार्थयोर्मध्ये यत्र वास्तवो भेदः तत्र द्वन्द्वः इति सूत्रार्थः तर्हि प्रकृते तु समस्यमानयोः पदार्थयोर्मध्ये भेदः एव नास्ति नीलघटयोरभेदः इत्यत्र वा भवतु प्रमाणप्रमेय इत्यत्र वा भवतु तर्हि कथं वा तत्र द्वन्द्वः इति आशङ्का सूत्रोपात्त द्वादशविध प्रमेयान्तर्गत मनोबुद्धीन्द्रियाणां प्रमाणत्वेन प्रमाणप्रमेयोः भेदाभावात् कथं द्वन्द्वः इत्यर्थः तत्र समाधानं तत्र नीलादिपदस्य नीलत्वे घटपदस्य घटत्वे लक्षणा नीलपदस्य नीलत्वे घटपदस्य घटत्वे तर्हि नीलत्वे नाम नीलरूपे इति वा भवतु नीलरूपे इति स्वीकुर्वन्तु घटपदस्य घटत्वे लक्षणा घटत्वं भिन्नं नीलत्वं भिन्नम् अतः समस्यमानयोः पदार्थयोर्मध्ये तत्र क्लेशः नास्ति तर्हि इदानीं शङ्का भवति पुनः यदि नीलघटयोः इत्यस्य नीलघटत्वयोरित्यर्थः तर्हि तयोर्मध्ये कथं भेदः पुनः अग्रे गत्वा अभेदः इति उच्यते खलु तर्हि अभेदः कथं वा नीलत्वघटत्वयोः भवितुमर्हति इति चेत् अभेदः इत्यस्य आश्रयाभेदे तात्पर्यं लक्षणा इत्यस्य च आश्रयाभेदे इत्यर्थात् तर्हि नीलत्वघटत्वयोः यद्यपि भेदः तयोराश्रयस्तु अभिन्नः इत्यस्मिन्नर्थे नीलघटयोरभेदः इति प्रयोगः इति उच्यते लक्षणा तथा च तयोर्भेदसत्वात् द्वन्द्वः इति भावः तयोर्नाम नीलघटयोर्मध्ये इति भेदसत्वात् तर्हि नन्वभेदे अभेदः इत्यसङ्गतं नीलत्वघटत्वयोः अभेदाभावात् इत्यत आह अभेदे इति अभेदः इत्यस्य तर्हि अन्ततो गत्वा तर्हि प्रमाणप्रमेय इत्यादिसूत्रेपि प्रमाणशब्दस्य प्रमाणत्वं प्रमेयशब्दस्य प्रमेयत्वम् इत्यर्थः आश्रय तर्हि तत्र तु अभेदः इत्यादि क्लेशः नास्ति तर्हि द्वन्द्वसमासस्तु भेदे सति द्वन्द्वः इत्यस्य उपपत्तिस्तु कथम् इत्युक्तौ तेषां भावप्रधाननिर्देशत्वं स्वीकृत्य तेषां परस्परं भेदसम्भवात् तत्र द्वन्द्वः इति तत्र समाधानं प्रकृते तु एवम् अभेदः इति कथम् इति चेत् आश्रयाभेदः इत्यर्थः इति प्रकृते अभिप्रेतुम् अत्रैव स्थापयामः।